ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ तत्सत् ब्रह्मण अस्मिन् द्वितीय परार्धे श्री कल्पे वैविष्यत मन्वन्तरे अष्टविंशतितमे कलियुग कलि प्रथम चरणे चैतन्य अवतारे भूलोके जम्बूद्वीपे भारतखंडे आर्यावर्त देश अंतर्गतायां पश्चिमबंग अलीपुरद्वार कुमारग्राम बरविशा लाल स्कूल श बास भवने 39 500 श्री गौरवदे 31 1400 बंगाब्दे 25 200 খ্রিস্টাব্দে মাসন उत्तम मास पौष मासे शुक्लपक्षे पूर्णमासी तिथौ सोमवासरे आद्रा नक्षत्र इंद्रयुगे বৃষ্টিকারণে मिथुन राशि स्थितौ चंद्रे धनुराशि स्थितौ सूर्ये उत्तरायणे अहम नाम उच्चारण करो, गोत्र उच्चारण करो। अहम अधुना श्रीमद् भगवद् गीता यज्ञ स्थान देवता वास्तुदेवता 64 जुगिनी आदि सर्वेभ्यो होम यज्ञ कार्ये विनियोगः। उक्त यज्ञ प्रभावेन मम पूर्वकृत पाप ताप अपराध आदिदैविक आदिभौतिक आध्यात्मिक तीर्थजला निवारणार्थे राधाकृष्ण शिवाभज परिचर्य रस आस्वादनं शुक्लवार्ते इदं कार्ये विनियोगः। যজ্ঞকুণ্ডে কাষ্ঠ দেও, যজ্ঞকুণ্ডে কাষ্ঠ দিয়া হাতের মধ্যে ফুল নেও, ফুল নিয়ে অগ্নিদেবকে আহ্বান করো। ওম প্রজাপতি বিষ্ণু ঋষি বৃহতিশ্চন্দ শ্রী বিষ্ণু দেবতা অগ্নি স্থাপনে বিনিযোগঃ। ওম ভূ ভুবঃ স্বঃ ওম অগ্নিতম মুখম সর্বং দেবতানাং সপ্তচির ভৃতন্তে आगच्छो भगवान् अग्नि यज्ञ अस्मिनां सन्निधो भवः तं ज्योति श्री रविचन्द्रः विद्युतो सवर्णो तारकाः सर्वस्वां तेजस्वानां ज्योतिदीपं ज्योतिं स्थितः नमो नमः। ॐ म्रीरनम्नः अग्नि अग्रे विश्वनश्वः यहाँ गच्छः यहाँ गच्छः यहाँ तिष्ठः यहाँ तिष्ठः मम पूजा गृहाणां कुरु कुरु। बोलो अग्निदेवाय की जय। আবার হাতে নাও ফুল। ओम तप्तं भोज प्रज्ञानं शङ्खचक्रगदां भोजे लम्बं शङ्ख चतुर्भुजनं सन्तं दीपनं वासनं पुटककिरीटिं कट्टं कुरुक्षेत्रपुराङ्गणे शिवत्सलपक्षिमानं कस्तूरवनमालिने ॐ नमो नारायणाय नमः। একবার একবার করে দাও, অল্প অল্প করে। কৃষ্ণায় নমঃ, কর্ণিকায় নমঃ, রক্তায় নমঃ, উদগায় নমঃ, সুপ্রভায় নমঃ, বহুরূপায় নমঃ, অতিরিক্তায় নমঃ, অগ্নিসপ্তজিহ্বাভ্য নমো নমঃ। পূজা করিষ্যামি। আবার হাতের মধ্যে ফুল নাও, ধ্যান করো অগ্নিকে। हरि ओम अतो नित्यं देवैक नारायणं ब्रह्म नारायणं शिवश्च नारायणं रुद्रश्च नारायणं शत्रश्च नारायणाय वासुव अश्विनीश्च नारायणं सर्वश्च ऋषय नारायणं कलाश्च नारायणं दीर्घश्च नारायणाय मधुश्च नारायणं ऊर्ध्वश्च नारायणं मूर्तिश्च नारायणं अमूर्तिश्च नारायणं अन्तर्वज्यश्च सर्वदेवतेभ्यो अग्निस्वरूपेण नारायणाय नमो नमः। দিয়ে দাও আবার নাও। ओम अतो पुरुषं वै नारायणं अतो कम्मयायं भुजयं सज्जमानं प्रजामं सज्जिनैनं नारायणं ब्रह्मणं जायते नारायणं इन्द्रादि जायते नारायणं द्वादशादित्य एकादश रुद्रहं सर्वदेवतत्वं सर्वऋषयं सर्वाणि भूत नारायणं देवं पुरुषोत्तराणं नारायणं पर्यन्ते नमो नमः। আবার নাও। ओम नारायण देवं सर्वं भुज्यदाजुत भवेति मतो नित्यं निष्क्रियं निराकल्पते निरञ्जनं शुद्धं देवं एकनारायणं तं द्वितीयानं अस्ति कश्चित् सैव वेदं विद्यानं सहितं कृत्तानमय प्रभावेन प्रमाण प्रवेश प्रमाण प्राण विष्णु ऐक्य परमैभ्राय विष्णु ऐक्यं परमैभ्राय ओम नारायणाय नमो नमः। বলো অগ্নি দেবায় কি। অগ্নির শিখা দেখা যাচ্ছে, জিহ্বা উঠেছে অগ্নির, উঠে নাই, আবার না ফুল। ओम एतद् वै नारायणं ब्रह्मणं देवकीं पुत्रं ब्रह्मणं मधुसूदनं ब्रह्मणं पुण्डरीकाक्षं ब्रह्मणं विष्णु अर्चितं मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदन मङ्गलं ऋषिकेश मङ्गलतनय हरि विष्णु उच्चारणमात्रेण कृष्णस्य स्मरणादेव सर्वमश्च विघ्नं नश्यन्ति मङ्गलतं न संशय। श्रीजनार्दनाय सर्वांग श्रीकृष्णाय अग्नितेजस्वरूपाय अग्निदेवतेभ्यो नमो नमः। পাঁচবার ঘি দিবেন, 5 ফোঁটা জলে ফেলবেন। ओम प्रजापति विष्णु ऋषि गायत्री छंद श्री विष्णु देवतां व्यस्त समेत महावेद होमं विनिजगो भूभुवः स्वाहा। जले फेलो। ओम प्रजापति विष्णु ऋषि छंदं श्री अच्युताय देवतां व्यस्त समेत महावेद होमं भूभुवः स्वाहा। तृतीयबार ओम प्रजापति विष्णु ऋषि छंदं श्री अच्युतम देवतं विष्णुवेत महावेद होमं विनिजगो भूभुवः स्वाहा। ओम प्रजापति विष्णु ऋषि छंदं श्री नारायण देवतं विष्णु समेत महावेद होमं विनिजगो भूभुवः स्वाहा। ओम प्रजापति विष्णु ऋषि मदनोक्तं देवतां विष्णुवेत महावेद होमं विनिजगो भूभुवः स्वाहा। ओम प्रजापति विष्णु छंदं श्री शंकर्षण देवता विष्णुवेत महाहोम विनिजगः ओम इदं वन्दन भूभुवः स्वाहा। बोलो अग्निदेव भगवान की। অগ্নি সপ্তজিহ্বা না দেখা পর্যন্ত আমার শান্তি নেই। এবার আমি এখান থেকে দেখতে পাচ্ছি, বুঝেছেন? তোমরা তো কাছে আছো, তোমরা দেখতেছো, আমি তো দূরে আছি, দূরের থেকে দেখতে একটু সময় লাগে তো। এবার সবাই মিলে চরু দেন। হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে স্বাহা। আজকে আমাদের সুদর্শন যজ্ঞ হবে, অতএব সুদর্শন যজ্ঞের আহুতি প্রদান করো। ওম শ্রীং চক্রায় সুদর্শনায় স্বাহা। ওম ভৌমাং চ হি अंतरिक्षाय च अपातायं पृष्ठं तो अगतं रक्षामि करोति भगवान् विश्वरूपिणी जनार्दनाय सुदर्शनाय स्वाहा। ओम नमो भगवते भूभू सुदर्शनो दुष्टं दारिद्र्यं दूरितं हन हन जहि जहि पापं पापं मतो मतः मम आरोग्यं कुरु कुरु ठां ठां ह्रीं ह्रीं ह्रूं ॐ सहस्रनाभं हुं पट्टे स्वाहा। ॐ त्रैलोक्यभयं कर्ताहं तमज्ञायायं जनार्दनः सर्वदुष्वाणि रक्षांसि कायं नायं च सत्तमं स्वाहा। ॐ ॐ नमो भगवते महासुदर्शनाय स्वाहा। ॐ नमो भगवते महोग्राय स्वाहा। ॐ नमो भगवते महाचक्राय स्वाहा। ॐ नमो भगवते महामन्त्राय स्वाहा। ॐ नमो भगवते महावीराय स्वाहा। ॐ नमो भगवते महातेजाय स्वाहा। ॐ नमो भगवते महाभयंकराय स्वाहा। ॐ नमो भगवते सर्वदुष्टभयकराय स्वाहा। ॐ सर्वशत्रु ग्रसो ग्रसो स्वाहा। ॐ सर्वशत्रु भक्षो भक्षो स्वाहा। ॐ परमन्त्राहं ग्रसो ग्रसो स्वाहा। ॐ परमन्त्राय भक्ष भक्ष स्वाहा। ॐ परजन्त्राय ग्रस ग्रस स्वाहा। ॐ परजन्त्राय भक्ष भक्ष स्वाहा। ॐ पराशक्ति ग्रस ग्रस स्वाहा। ॐ परोशक्ति भक्ष भक्ष स्वाहा। ॐ मुडान ग्रहान ग्रस ग्रस स्वाहा। ॐ मुडान ग्रस ग्रस भक्ष भक्ष स्वाहा। ॐ दत्तो धनव ग्रस ग्रस स्वाहा। ॐ दत्तो दानवो मत् भक्ष भक्ष स्वाहा। ॐ राक्षसान ग्रस ग्रस स्वाहा। ॐ राक्षसान भक्ष भक्ष स्वाहा। ॐ डाकिनी शाकिनी ग्रस ग्रस स्वाहा। ॐ डाकिनी शाकिनी पक्ष भक्ष स्वाहा। ॐ बेतलाधीन ग्रहान ग्रस ग्रस स्वाहा। ॐ बेतलाधीन ग्रहान भक्ष भक्ष स्वाहा। ॐ गंधर्व भक्ष भक्ष स्वाहा। ॐ गंधर्व ग्रस ग्रस स्वाहा। ॐ जक्ष ग्रस ग्रस स्वाहा। ॐ जक्ष भक्ष भक्ष स्वाहा। ॐ भूत ग्रस ग्रस स्वाहा। ॐ भूत भक्ष भक्ष स्वाहा। ॐ प्रेत ग्रस ग्रस स्वाहा। ॐ प्रेत भक्ष भक्ष स्वाहा। ॐ ब्रह्मराक्षसादीनं ग्रस ग्रस स्वाहा। ॐ ब्रह्मणादिराक्षस भक्ष भक्ष स्वाहा। ॐ सर्वोपद्रव द्रहो द्रहो स्वाहा। सर्व अमंगल मथो मथो स्वाहा। छिं छिं भीं भ्रीं ध्रीं ध्रीं खादाय खदाय कलाय कलाय कुरु कुरु ॐ हुं फट् स्वाहा। यथा विष्णु स्मृति सिद्धं संकयं खति पातकं तस्यैव सकलं दुःखं प्रशमन्तु सुदर्शनाय स्वाहा। इदं ब्रह्म परितगीतं सो सर्वात्मभयनाशनं सर्वाभीष्टो प्रदौ सर्वा सर्गरोगो निवारणं स्वाहा। সুদর্শন যজ্ঞ কার্য আমরা এখানে সমাপ্ত দিলাম। এবার স্থান দোষ নিবারণ করার জন্য 64 যোগিনীর যজ্ঞ কার্য হবে। এটা বাস্তুদোষ নিবারণ করার জন্য করতে হবে। হাতের মধ্যে বেলপাতা নেন, ধ্যান করুন। ওম পাশালক্ষ মালিকাম ভুজো শ্রেণীভুভাইভো সৈমায়াম পদ্মাসनं স্তनं ধ্যাनं त्रৈলোকা। प्रिय श्रियं त्रैलोक्यमातरं गौरवर्णा सुवर्णाञ्च सर्वै अलङ्कारभूषितं ऋग्णा पद्म व्यगिरकर वरदं दक्षिणेतुहं নমো নমঃ। দিয়ে দাও পাশে, আবার নাও। হরি ওম নমস্তে সর্বদেবানাং বরদায়ি হরিপ্রিয়ে যদ্রাজন্তিং প্রসন্নানাং শামে ভবানীম अर्चनम महालक्ष्मी च विद्महे विघ्नपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ विश्वरूपस्य भजं सिंहे पद्मं पद्मायं शोभायां सर्वत्र प्राहिमां देवी महालक्ष्मी नमस्तुते। ॐ त्रैलोक्यं पूजितं देवीं कन्मया विष्णुवल्लभे यथार्थं सुस्थिरं कृष्णं तथा भावमयि स्थिता ईश्वरी कमला लक्ष्मी कमलं भूतं हरिप्रिया पद्मा पद्मालयं संपदं पद्मासिं पद्मायोनि दादुस्वानि मंगलात्म लक्ष्मी संपूर्ण यात्परे स्थिरा लक्ष्मी भविते तस्यं पुत्रधराभिसह नमो नमः। এবার সবাই শুরু করেন একসঙ্গে। ওম শ্রীং ব্রহ্মণ্যে স্বাহা। ওম শ্রীং দিব্যযোগিন্যে স্বাহা। ওম শ্রীং ব্রহ্মযোগিন্যে স্বাহা। ওম শ্রীং মহাযোগিন্যে স্বাহা। ওম শ্রীং সিদ্ধিযোগিন্যে স্বাহা। ওম শ্রীং মহেশ্বরীর্বিযোগিন্যে স্বাহা। ওম শ্রীং পিতাশিনী সর্বমহাযোগিন্যে স্বাহা। ওম শ্রীং কালরাত্রিযোগিন্যে স্বাহা। ওম শ্রীং নিশাবলিযোগিন্যে স্বাহা। ওম শ্রীং বৈষ্ণবীর্বিযোগিন্যে স্বাহা। ওম শ্রীং সুরসুন্দরীযোগিন্যে স্বাহা। ওম শ্রীং রুদ্রবেতালীযোগিন্যে স্বাহা। ওম শ্রীং ডাকিনীযোগিন্যে স্বাহা। ওম শ্রীং কঙ্কালীযোগিন্যে স্বাহা। ওম শ্রীং কামুকীযোগিন্যে স্বাহা। ওম শ্রীং ওঙ্কারীযোগিন্যে স্বাহা। ওম শ্রীং ভুবনেশ্বরীযোগিন্যে স্বাহা। ওম শ্রীং ঊর্ধ্বরেশীযোগিন্যে স্বাহা। ওম শ্রীং অন্দ্রীযোগিন্যে স্বাহা। ওম শ্রীং মনোহরাযোগিন্যে স্বাহা। ওম শ্রীং বিরূপাক্ষীযোগিন্যে স্বাহা। ওম শ্রীং শশাঙ্গীযোগিন্যে স্বাহা। ওম শ্রীং নাগভীযোগিন্যে স্বাহা। ওম শ্রীং বীরভদ্রাযোগিন্যে স্বাহা। ওম শ্রীং হটকারীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং ধূম্রমারীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং রক্তাক্ষীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং মহাকালীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং কনকবতীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং গৌরহাযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং রাক্ষসীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং বিশ্বরূপযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং ভয়ঙ্করীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং কামাক্ষীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং উগ্রচামুণ্ডযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং ভূষণাযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং নতিনীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং কামেশ্বরীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং ত্রিপুরান্তকাযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং বীরকমলকারীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং চণ্ডীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং বরাহীযোগিন্যে স্বাহা। ওম হ্রিং শ্রীং মুণ্ডধারীযোগিন্যে স্বাহা। ॐ ह्रीं श्रीं भैरवी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं हस्तिनी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं कपाली जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं रति सुन्दरी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं क्रुधा जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं प्रत जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं घटवागिनी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं दीर्घानि वृत्ति जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं मालती जोगिन्ये स्वाहा। ॐ श्रीं मंत्र जोगिन्ये स्वाहा। ॐ श्रीं रक्षाणि जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं मालिनी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं पद्मिनी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं ग्रहाणि जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं कदंगी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं काटकी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं शुभा जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं क्रिया जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं दुति जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं करालाली जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं काकदिष्ट जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं मधुवती जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं शङ्करी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं पलहिनी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं लक्ष्मी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं लौला जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं मधुमूर्ति जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं दुर्जरी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं दुर्मुखी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं विषभोजनी जोगिन्ये स्वाहा। ॐ ह्रीं श्रीं ब्रह्मणि महेश्वरी वराह नरसिंही कौमारी विनयायिकी वैष्णवी औन्द्री चंद्री आग्नेय चंद्रीः चांद्रीः मार्कंडो मा चामुंडे वारुणी वायव्ये सर्वकाम फलप्रदे रक्ष रक्ष प्रचंड दिव्य इंद्र उपेंद्र भगिनी जये विजये शांति पुष्टि तुष्टि कृति विवर्धिनी कामयसे कामभूते सर्वकाम वरपद सर्वभूतेषु मां प्रिय कुरु कुरु स्वाहा। ॐ सर्वकाम सिद्धार्थे अहमाम् इदं होमं करिष्यामि स्वाहा। ॐ नमो भगवते वासुदेवाय असुर दैत्य दानव नाग गंधर्व यक्ष रक्ष राक्षस भूत प्रेत पिशाच कुष्मांड सिद्ध योगिनी डाकिनी कंदर्प रोगान ग्रह नक्षत्र दूषण उग्र ग्रहयंश्च अनन्याय दोष हन हन दह दह पच पच मत मत विदंसाय विदंसाय विद्राय विद्रावाय विचूर्णाय विचूर्णाय शंकेन चक्रेण वज्रेण खड्गेन शूलेन गदाया मुसलेन हलेन दामोदरं भीष्मः कुरु कुरु स्वाहा। हरि ओम सर्वदेव महेश्वर सर्वग्रह निवारणां डाकिनी विध्वंसाय जनार्दनाय नमस्तुते स्वाहा। এবার আমরা শ্রীমদ্ ভগবদ গীতা যজ্ঞতে প্রবেশ করব। গীতার দুই অধ্যায় এখন যজ্ঞ কার্যক্রম। ওম নমো ভগবতে বাসুদেবায়। ওম। तत्सत् श्रीमद् भगवते गीता पंचदश अध्याय पुरुषोत्तम युगः भगवान् वाच स्वाहा। उरिदमूलङदौशाकयस्ततं प्रवरुद्वायां चन्दं सिनियति प्राणिनिजत्वं देवश्च वेदविति स्वाहा। अधुश्च उरिदं वसदां तित्थं स्वाकं गुणं प्रभवानं विषयं बलवाल हरिश्च मुलनामन्नं नित्यं सुततानि कमानं बन्धानि मनुष्यलोके स्वाहा। नर्वस्यं अतो लुभयन्ति नातुं चन्नानि मंसं पुंदिष्टाति अस्तुतमेयं सर्वेतमकोलं स मशङ्करं सस्येन धीरेण चित्त स्वाहा। तप्तपदं तके परिमाणकृत दिव्यं तस्वेन कृत्तान निर्विदन्ति प्रायं तमेव चन्नं पुरुषं प्रबन्धेहि तत्र प्रभृतिदीनां सत्त्वानि पुराणि स्वाहा। निर्माणमोहोजितसङ्गदोषा अद्दात्मनेत्रं विनिवृत्तिकामा दत्ते निमगितं सुखदुःखसङ्गे कृतानुवृद्धानं पुरा अमध्वायां तत् स्वाहा। न तद्भासयति निसृजनार्कसङ्कर्तनपावकं जगदृन्दाननिर्भेतेन तद्भावं परमं मम स्वाहा। मामेव लोकनं जीवभुक्तं स्नान्तरं मनोदृष्टम् इन्द्रियाणि भक्तदानि कर्माणि स्वाहा। शरीरं जलमपेनातिविरुद्धं वृद्धानुसंसितकापरिणं परिमन्दिष्टनतं संजामि वायुगन्धाभिविवाभिष्टं स्वाहा। सुदृढं जगदपशवारणं राशरङ्गानमेव च अधिष्ठानमनुष्ठाय विषमावन्तनोपसिद्भवति स्वाहा। अतिक्रमान्तं नित्यं वापि भञ्जनं सगुणावैतं भण्डनगुणानं पश्यन्ति पश्यन्ति ज्ञानं रक्षितं स्वाहा। जलन्तं जुगानिश्चयनानं पश्यन्तामन्वत्मं अवस्थितमसज्जं तन्नं लिब्धनुपश्यतैव चतुष्य स्वाहा। यदा यदादितङ्गातः तेजो जगतद्भासयन्माकिलमय्यन् यश्च चन्द्राणि जातवेनिशितं तेजश्च विद्यते कामं स्वाहा। गन्मपश्चं च भूतानि धरयमज्जन्तमोदजल्लयाम पूजामि चौषधि सर्वानं सिंहं भूतानं रसात्मक स्वाहा। अङ्गविष्णुं तरङ्गभूतं प्रणं देहमाश्रितं प्रणाम प्राणं सुरक्षितानां पञ्च नम अन्नं चतुर्विधं स्वाहा। सर्वं चन्न सर्वाणि भावं वृद्धानं विद्यमानद्वयं सर्वे वेदेषु सर्वदीनं विद्यां वेदान्तं वृत्तं वेदवीतजन्नं स्वाहा। हरि ओम दावीनं पुरुषलोकमे कय करहै वचन गौरमय सर्वाणि चन्द्राणि प्रतिष्ठित करं उच्यते स्वाहा। तमं पुरुषं वृद्धाय पुरुषमद्वानुमृदाय कं यत् लोकेन दुतमवनाति भगवादिष्टपर्यं ईश्वर स्वाहा। यस्मां करमि देवेन मन्दितकराय पिङ्गदिष्टं ततो अस्मिन् लोके वेदिं सरस्वतीं पुरुषोत्तमं स्वाहा। यो मामेव वैष्णव संजग्गं जातिं पुरुषं वृद्धमम सर्वमिदं जानन्ति मां सर्वभावेन भारत स्वाहा। इति गुज्जतो शस्त्रम् इदमुक्तनमयानागं एतद् वृद्धा बुद्धिमानं संकृतवृत्तश्च भारत स्वाहा। इति श्रीमद्भगवद्गीता पुरुषोत्तम योग नामक पंचशुद्धाय स्वाहा। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतकृष्णासाय गोविन्दाय नमो नमः स्वाहा। श्रीमद्भगवद्गीता षोडशाध्याय स्वाहा। दैवासुर संपूर्ण विभाग युग नामक स्वाहा। भगवानुवाच स्वाहा। अभयं सत्यं संसिद्धमेति ज्ञानं योगं व्यवस्थितं ध्यानं सैवं जिज्ञं श्रद्धयं तपमज्जपयं स्वाहा। अहिंसं सत्यमं प्रथमं त्यागं सन्तिर्विद्धानुसूपमोदयं भूतनसंविभायं आदर्थं हृदयं चापलं स्वाहा। त्यजोकमाहृतिं सैवं वृद्धनं नातिमावृत्ति भवन्ति सम्पददैवनं विजयन्तं भारत स्वाहा। दम्भो दर्पो अभिमानश्च क्रोधं पुरुष। एव च अज्ञानं च अभिजातश्च पत्तः सम्पदनामोरीष्मं स्वाहा। दैवीं सम्पदि मोक्षाय विवदानमसुरिः मातः नातां शोचिं सम्पदं देवान् भुवानो पाण्डव स्वाहा। दोहोतवशुरुभ्यस्मिन् देवासुर एव च देवं अद्वैतनभक्ताय नमः श्रीं स्वाहा। पवृतं च निवृतं च जनानां शोचिं च अप च आरोचन सत्यं दृष्टनि विद्यते स्वाहा। असत्यम् अपनवृद्धं जगदारुरणनाशनम् अपरिरपरशपरहारितम केवलं कामहेतुकं स्वाहा। एतात् दृष्टममद्भायाय नष्टातामनुजल्पबुद्धाय प्रवद्यपन्तमग्राह कर्माणामकयानं जगतो योगिता स्वाहा। कामवपनीतं ऋषुरब्रह्म दम्भमानन्दम्बितामोहद गृह्णत तद्शुद्धयं ग्राहणं भक्तितां शुचिः स्वाहा। मम चिन्तामयापि मे गणितं प्रलयान्तमुपाश्रितं कर्मयोगभोगान् परमाणु यथा विद्यते निश्चिता स्वाहा। आशापाशुदेवुद कामाक्रोधपरायणमेयन्त कामभोगान् च कमन्नन्वन्त कश्चन स्वाहा। इदम् अद्य मया लभितमिदं प्रत्यगमनोकारम् इदमृद्धमापीमं गोविन्दे पुनरुद्धं स्वाहा। आसुममहुदोषेण सम्यचं च प्रामोदम् ईश्वरसुखमाजनं भूमिं विश्वसुतं गुणवान् स्वाहा। अरड्डविजनमामृण्डामे कोशो कर्मन्तिनो सुधिष्ठिनमायः जयस्तं ददाशिवन्नयमिति रक्षनुहनं स्वाहा। अनेकचित्तविभ्रान्तमोहजलसमापितभौमितो कामयोगेन विश्वनरकशोचिं स्वाहा। आत्मविश्वध्यानशोचिं धनमामृण्डद्रामृतं यजन्ते नाम यज्ञेन तदम्बेन अभिधिपूर्वकं स्वाहा। अहंकार बलं दर्पं कामक्रोधसंस्थितः मामवन्ते परदैवेषु वृद्धानुवृतं भावसुखयः स्वाहा। तानहं तदीयं गौरणं सर्वे संसारेण नराधनं किम्पन्तु मधुर्विस्तानुयोगिन स्वाहा। आश्रमजगिनमप्नुवत् भट्टं जन्मानि जन्मानि मामापदेवन्तेयो ततोऽन्तरदमानं गतिं स्वाहा। त्रिविधनरकरेषु नरकनाशनासर्गम् आत्मानं कामं क्रोधं यथारूपः सदां दैवं जगते स्वाहा। यदि विविधतो गन्धैकौ तमुदाराणि विद्यन्नाचु आचरवैरं जयानं च जन्ति परमागतिं स्वाहा। यत्र शास्त्रविधिर्सञ्जाय वर्तते कामकातनघोष न च सिद्धिमवाप्नोति न सुखं न परागतिं स्वाहा। तत्शास्त्रं प्रणम्यति करिज व्यवस्थितं इञ्जं सहस्रं विधानकृतं कर्मं कर्तरि महाशशि स्वाहा। इति श्रीमद्भगवते गीता दैवासुर संपन्न विभाग योग नामक षोडशाध्याय स्वाहा। আজকে আরো একটু বেশি করে দেই, তাহলে আগামী কালের জন্য আমাদের সুবিধা হবে। কালকে তো বেশি বিবাহ দিতে হবে, তো আজকে গীতার সম্প্রসারণটাও আমরা করে দিচ্ছি। ওম নমো ভগবতে বাসুদেবায়। শ্রীমদ্ভগবদ্ গীতা সপ্তদশাধ্যায় স্বাহা। শ্রদ্ধাতৈ বিভাগ যোগ স্বাহা। अर्जुन उवाच स्वाहा। जोषस्रविद्मासुञ्जं जयन्ति सन्तमापितं तेषां निष्ठा तोका कृष्ण समावर्तकरजस्ततो स्वाहा। भगवान् उवाच त्रिविधा भगवती श्रद्धां देहिनां स्वस्वभावं सात्विकं राजसिकं तमसिकं स्वाहा। श्रद्धानुर्वाणं सर्वाणं सर्वसिद्धः भवन्ति भारत श्रद्धायमानम् अयं पुरुषं यो श्रद्धां स एव च स्वाहा। जजन्ति सत्त्विकदिवानं चक्षुरक्षसिनामनदृश्यकेतनं भूतनागासिद्धमोहितं जजन्ति तमसा जनाः स्वाहा। वशस्वभीतं घोरं तस्मै दीयं तपोजनः दम्भयङ्करं सुजनं कामोरागं विलम्बस्य स्वाहा। এবার আরতি তৈরি করো।